गणाधिपरिध्यानपूजाख्यङ्कर्म करिष्ये। ॐ गणानान्त्वा गणपतिगुं ववामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्वन्नोतिभिः सीरसादनम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चात्ता आदो पुरस्तात्ता आदो अवोत्तरात्ता आद अवदक्षिणात्ता आद अवचोर्ध्वात्ता आद अवाधरात्ता आद सर्वतो मां पाहि वाहि समन्ता त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणारीं पूर्वमुच्चार्य वर्णारीं निरन्तरं मनुस्वारप्रदरः अर्धे नृतं दारेणुद्धं येदत्तोमनुस्वरूपं गकारपोर्वरूपम् अकारो मध्यमरूपं मनुस्वारचान्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैचा गणेश विद्या गणगुरुजिः जगद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणिं समर्पयामि आसनार्थं पुष्पाणिं समर्पयामि ॐ इमं मे वर्णश्रुतेव मद्या च वृणया त्वामवस्रातिके दत्त्वायामि वन्दमान सदा चास्तो यमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षाय नमः ॐ इमं मे वर्णश्रुतेव मद्या च वृणया त्वामवस्रातिके दत्त्वायामि वन्दमान सदा चास्ते यजमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिने नमः भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि वर्णान्तर्यामि भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि आवाहिता देवताभ्यो नमो नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्धम् उपवीतार्धं च अक्षतां समर्पयामि वस्त्रार्धम् उपवीतार्धं च अक्षतां समर्पयामि दिव्यश्री चन्दनं समर्पयामि गन्धद्वारां तदादुष्टां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपये हरिद्राचूर्णं समर्पयामि कुङ्कुमारि परिमलद्रव्याणीं समर्पयामि ॐ विष्णोर्नुकं वीर्याणि प्रवोजं यः पार्थिवान् विमेरजागुं श्रियोऽस्कभायुरुत्तरकं सरस्तं विचक्रमाण स्त्रेदोर्गायो विष्णोरराटमसि विष्णो पृष्ठवसि विष्णोष्टप्त्रे स्तो विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वां नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् लक्ष्मीनारायणाभ्या नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि ॐ अग्निर्नप्पाकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविराजं जुहोतनाय यस्य वाञ्जरश्पयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्तिकाभिर्विसंवसानः अग्निर्नो देवस्व विदधातो प्रजापते रोहिणी वेरुपत्नी श्रीसुब्रह्मण्यस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणिं समर्पयामि ॐ नीलां देवीकुं शरणमहं प्रपद्ये सुतरसे तरसे नमः गृणाहि गुरुपते सविरादिपत्तये प्रेस्पदे वृन्दिराजानोऽस्तु ध्रुवादिशा विष्णुपत्निघोराष्ट्रे जाना हनुता प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवत् श्रीमहासरस्वत्यै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि
आसनार्थं पुष्पाणीं समर्पयामि। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्थलंबोधराय करंदाय विघ्नविनाशिने शुभदाय श्रीवरदमूर्तये नमो नमः। श्रीमन्महागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि। प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सर्वं नमामि परमात्मिकां वाचं पद्मालयां पद्मां ज्योतिं स्वाहां सुधां सुधां धन्यां हिरण्महीं लक्ष्मीं नित्यपुष्टां विभावरीं अतिदीप्तां वसुधां वसुधारिणीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूसमस्तरे वनितां लोकैकदीपाङ्कुरां श्रीवन्वन्दकटाक्षलब्धः ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरिता वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीरवरलक्ष्मी सा प्रसन्ना मुदरवरा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मीम् आवाहयामि स्थापयामि पूजयामि। महालक्ष्मी नमः। ध्यायामि ध्यानं समर्पयामि। ओम निनावेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ श्रीवेङ्कटेश्वरस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्री आञ्जनेयस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि आञ्जनेयस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि। ओम हिरण्यवर्णां हरणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममाह जातवेदो लक्ष्मीमनवगामिनीं यस्यां विन्देयङ्गामश्वं पुरुषाणहम् अश्वपूर्वामृतमद्यामस्ति नागप्रबोधिनीं श्रियं देवीमुपक्मये श्रीर्मादेवी च कांसोऽस्मितां हिरण्यप्राकारभार्तां ज्वलन्तीं दुप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्मये श्रियं चन्द्रां प्रभासां विशजा ज्वलन्तीं श्रियं लोके देवजिष्टां मुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य त्वां त्वां ऋणे आदित्यवर्णे तपसोऽतिजात वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायस्य भाग्य अलक्ष्मीः उभयतमां देवसवकीर्तिश्चमनिनाथः प्रादुर्बोधोऽस्मि राष्ट्रे सङ्कीर्तिवृद्धिं ददातु मे शुक्तिवासामलां ज्येष्ठा लक्ष्मीर्नादयाम्यहं। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि लक्ष्मीः प्रचोदयात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीलक्ष्मी अयवदनस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेण स्थानं समर्पयामि। ओम आपो इष्टामयो भुवः स्थानभूते साधनः महेरणाय चक्षुषे शिवतमोरधस्य वाजेतनः वृषतीरिव मातरः तस्मारङ्गमावो यस्य क्षयाय जन्मना आपो जनयदाचनः स्थानं समर्पयामि। स्थानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रार्धम् उपवीतार्थं च अक्षतां समर्पयामि। दिव्यश्रीचन्दनं समर्पयामि। ओं गन्धद्वारान्तरादिष्टां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां दामिहोपक्मये श्रियं मनसखा ममागूरिं वाचः सत्यमजीमहे पजोनां रूपमन्नस्य महि श्रीश्रियताम्यसः कर्दमेन प्रजाभूता मयि सम्भवकर्दमां श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु क्लीरमसि मे गृहे निज देवीं मातरं श्रियं वासे मे कुले
आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्महीं लक्ष्मीं जातवेदो ममावः आर्तामित्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्महीं लक्ष्मीं जातवेदो ममावः तां ममावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विधेयं गामश्वं गामश्वं पुरुषाणं पुरुषाणं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः वामनाय नमः ॐ श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः ओम दोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय वेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमः ओम प्रकृति ओम प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतहितप्रदाय नमः ओम शुद्धाय नमः विभुत्यै नमः ॐ सुरभ्ये नमः ॐ परमात्मकाय नमः वाचे नमः पद्माय नमः पद्मलाय नमः सुजय नमः स्वाहाय नमः स्वदाय नमः धन्याय नमः हिरण्मये नमः ओम लक्ष्मी नमः नित्यपुष्टाय नमः ओम विभावर्ये नमः ओम आदित्ये नमः दीप्ते नमः दीप्ताय नमः वसुदाय नमः वसुधारिण्ये नमः ओम कमलायै नमः ओम कान्तायै नमः ओम क्षमायै नमः ओम क्षीरोदसंभवायै नमः ओम अनुग्रहवरायै नमः ओम रुद्रये नमः ओम मनगायै नमः ओम हरिवल्लभायै नमः ओम शोकायै नमः ओम नमृतायै नमः ओम दीप्तायै नमः ओम लोकशोक विनाशिन्यै नमः ओम धर्मनिलयायै नमः ओम करुणायै नमः ओम लोकमात्रे नमः ओम पद्मप्रियायै नमः ओम पद्महस्तायै नमः ओम पद्माक्षै नमः ओम पद्मसुन्दर्यै नमः ओम पद्मोद्भवायै नमः ओम पद्ममुखे नमः ओम पद्मनाभप्रियायै नमः ओम रमायै नमः ओम पद्ममालाधरायै नमः ओम देव्यै नमः ओम पद्मिन्यै नमः ओम पद्मगन्धिन्यै नमः ओम पुण्यगन्धायै नमः ओम सुप्रसन्नायै नमः ओम प्रसारामुखे नमः ओम प्रभायै नमः ओम चन्द्रवदनायै नमः ओम चन्द्रायै नमः ओम चन्द्रसोदर्यै नमः ओम चतुर्भुजायै नमः ओम चन्द्ररूपायै नमः ओम इन्दिरायै नमः ओम इन्दुशीतलायै नमः ओम आक्लाजनन्यै नमः ओम पुष्टे नमः ओम शिवायै नमः ओम शिवकर्यै नमः ओम सत्ये नमः ओम विमलायै नमः विश्वजनन्यै नमः ओम दुष्टे नमः ओम दारिद्र्यनाशिन्यै नमः ओम प्रीतिविष्करणे नमः ओम शान्तायै नमः ओम शुक्लमाल्याम्बरायै नमः ओम श्रियै नमः ओम भास्कर्यै नमः ओम बिल्वलयाय नमः वरारोहाय नमः यशस्विन्यै नमः सुन्दराय नमः उदाराङ्गायै नमः ओम हरण्ये नमः ओम हेममालिन्ये नमः ओम धनदान्यकरे नमः ओम श्रीमहालक्ष्मी नमः ओम नानाविधपरिमलपत्रोष्पाणीं समर्पयामि सुपरिमलधूपमाग्रापयामि वनस्पतिर्भवेरिव्यै नानागन्धेषु सन्विधः अग्रे वस्सर्वदेवानां धूपोऽयं प्रतिगच्छतां धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि उद्दीप्यज्जातवेद भक्त्यन्यर्दिममापचोरक्यमक्यमावह जीवरञ्जरिजोरिजा साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि ओम या पलनेर्या बला पुष्पा यास्तपुष्पिणेः बृहस्पतिर्प्रचोदास्तान उञ्जन्वगुं वसः
फलनेर्यापला पुष्पायास्तपुष्पिणीः बृहस्पतिर्प्रचोदास्तानो उञ्चन्वगुं वसः ॐ भूमिर्भूम्नाद्योर्वर्णान्तरिक्षं महित्वा उपस्थेरेरेव्यतिरेक्तिमन्नादवन्नाद्यायाररे आयङ्गो पृष्टिरक्षमेणसरन्मातरं पुनः पितरं च प्रयन् सुवः त्रिगुं श्रद्धामि विराजितवाक्पदङ्गाय शुश्रिये अस्य प्राणादपानत्यन्तस्थिरतिरोचना व्यक्यन्मयि शुश्रुवः यत्वा वृद्धप्रोपमन्युनायुरवर्त्यासुकल्पमग्ने दत्तौ पुनः स्वोद्धीवयामसि सदने सत्यायने सीता ఇప్పుడు అట పోవాలా ఇటు పోవాలా ఎటు పోవాలి భూమిర్భూమ్నాద్యోర్వరుణాంతరిక్షం మహిత్వా ఉపస్థేరేరేవిరేక్తిమన్నారమన్నాద్యాయారరే ఆయంగో పృష్టిరక్షమీరసనన్మాతరం పునః పితరం చ ప్రయన్ సువః త్రిగుం శ్రద్ధామి విరాజితవాక్పతంగాయ శుశ్రియే సదనే సత్యాయనే సీతా సముద్రవతీ సావిత్రీ మనో దేవీ మక్యంగీ మహోదరణి महोदरणे महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रवत्ने व्यापिने सरजितयः वायुमती जलशयने श्रियन्दातारो परिमेदिने सोपरिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् विष्णोर्नकं वीर्याणि प्रवोजम्यः पार्थिवान् यो अस्कवायुरुत्तरकं सरस्तं विचक्रमाण स्त्रेदोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोष्टप्त्रेस्तो विष्णोस्युरसि विष्णो ध्रुवमसि वैष्णवसि विष्णवे त्वा तदस्य प्रियविवादो अस्यां नरो यत्र देवयो वदन्ति पुरक्षितिकं सुजनिमातकारात्रिर्देव प्रतिवेमेतयेताम् विचर्षमे शतर्षतं महित्वा आदित्या विश्वेतद्धेवा वसवस्तसमावरन् मेदिनी देवी वसुन्धरा स्याद् वसुधा देवी वासवी ब्रह्मवर्चसः प्रतिनोद्रि सतने सत्यायने सीता समुद्रवती सावित्री मनो देवी मह्यङ्गी महोदरणे महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरजितया वायुमती जलशयनी श्रियन्दातारो परिमेदिने सो परिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् नीलां देवीं शरणमहं प्रपद्ये सुतरसे नमः सदने सत्यायने सीता समुद्रवती सावित्री मनो देवी मह्यङ्गी महोदरणे महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरजितया वायुमती जलशयने श्रियन्दातारो परिमेदिनी सोपरिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् सदने सत्यायने सीता समुद्रवती सावित्री मनो देवी मह्यङ्गी महोदरणे महोद्यतिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सरजितया वायुमती जलशयने श्रियन्दातारो परिमेदिनी सोपरिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् निर्नप्पादकृत्तिकाः नक्षत्रं देवमिन्द्रियम्
मासां विचक्षणम् अविराजञ्जुहोदना यस्य पान्दिरश्पयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवस्सु विदे ददातु यथा जीवेम शरदः सवीरा रोहिणी देवदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिगं हविषा वर्तयन्तः प्रिया देवानामुपयातु यज्ञं सोमो राजा मृगशीर्षेण आगन्ने शिवन्नक्षत्रं प्रियमस्य राम आप्यायमानो बहुधा जने चोरेत प्रजां विरमाने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगं राजं प्रियतमं प्रियाणां तस्मै देव समिधा विदेवा शन्नयेद्विपदे शञ्जरिष्पदे तन्नयेरिद्विपदेशं ज्योतिष्पदे आर्द्रया रुद्रप्रथमानयेति श्रेष्ठो देवानां पतिरग्नियानां विश्वस्य वर्त्री जगतप्रतिष्ठापादे तां द्वेषो अभयन्नो अस्तो विवीरस्य पदयस्याम इदगुं सर्पेभ्यो अविरष्टुदिष्टम् आश्रेषा येषा अनुयन्तु चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो अवमागमिष्टाः सुधाभिर्यज्ञं प्रियदन्तु छन्दानि येन तिरक्ताः एवं लोकं प्रियतमं क्षियन्ते यागुश्च विद्मयागुं पूचनप्रविद्ममगास यज्ञकं वीर्यं गोमदश्ववदपसन्नुदेहा भगो हदाता भगैत्रदाता भगो देवी फल्गुणीराविवेशा भगस्येत्रं प्रसवं गमेधा आयातु देवस्य विदोपयातु हिरण्यैर्विदतैरन्तरिक्षैः अनुराधानमिषा वर्तयन्तः शरन्ते वेम शरदः सवीराया फलनीर्या फला पुष्पायास्त पुष्पिणी बृहस्पतिर्प्रसोदास्तान उञ्चन्वगुंव्रसः भूमिर्भूम्नाद्योर्वरुणान्तरिक्षं महित्वा उपस्थे रिरेविरेग्निमन्नादमन्नाद्यायाददे आयङ्गो पृष्ठलक्ष्मीरसन्मातरं पुनः అయ్యా మీరు ముందు రండి పువ్వు తీసుకొని పండ్ల మీద ప్రోక్ష్య పరిశిచ్య పండ్ల మీద బెల్లం ముక్క మీద బెల్లం ముక్క గణపతి ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ఓం వ్యానాయ స్వాహ ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ ఓం బ్రహ్మణే స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి ఉత్తరాభోజనం సమర్పయామి హస్తో ప్రక్షాళయామి పాదో ప్రక్షాళయామి తాంబూలార్తే అక్షతాం సమర్పయామి సువర్ణమంత్రపుష్పదక్షిణాం సమర్పయామి మంగళ నీరాజనదీపం సందర్శయామి వస్తున్నాను ఓం లక్ష్మీ చరణలాక్షాంగదాక్షాత్ శ్రీవత్సవక్షతే క్షేమంగరాయ దర్వేజాం శ్రీరంగేజాయ మంగళం శ్రియకాంతాయ కళ్యాణదకే హృదయే దినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం అస్తు శ్రీస్తరకస్తూరి వాసనావాసిదోరదే శ్రీహస్తిగిరినాథాయ దేవరాజాయ మంగళం కమలాకుజకస్తూరి కర్తమాంకితవక్షరే యాదవాద్నివాసాయ సంపత్పుత్రాయ మంగళం నీలాచలనివాసాయ నిత్యాయ పరమాత్మనే సుభద్రా ప్రాణనాదాయ శ్రీజగన్నాథాయ మంగళం సోచిష్టమాలికా బంధగంధబంధురిష్టవే విష్ణుజిత్తనూజాయై గోదాయై నిత్యమంగళం మంగళాశాసనపరైర్మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం ఆనందమంగళ నీరాజన నమస్కారం చేసుకోండి ఆనందమంగళ నీరాజన దీపం సందర్శయాం జలాదిక్యాం నమస్కారం సమర్పయామి
సార్ దీపం ఓం ధ్రువందే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రస్తాగ్నిస్తరాష్టం ధారయతాం ధ్రువం ధ్రువం ధ్రువేణ అభిషా తస్మై దేవ అభిబ్రవన్ అయం చ బ్రహ్మణస్పతి ధ్రువంతే ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రస్తాగ్నిస్తరాష్టం ధారయతాం ధ్రువం ధ్రువం ధ్రువేణ అవిషా తస్మై దేవ అభిబ్రవన్న అయం చ బ్రహ్మణస్పతి. ఓం వృద్ధ్యాస్మహవ్యే నమసోమసద్య మిత్రం దేవం మిత్రదయ్యన్నోస్తో అనురాధాన్ అభిషా వర్ధయంతః శతం దేవేమ శరదः సవీరా ఆయుష్యేవేంద్రియే ప్రతిష్టతి.